आञ्जनेयमङ्गलाष्टकं वैशाखि माश्रीकृष्णाय दशम्यां मन्दवासरे पूर्वाभाद्रप्रभूदाय मङ्गलं श्रीहनुमते करुणारसपूर्णाय फलपूपप्रियाय च माणिक्यहारकण्ठाय मङ्गलं श्रीहनुमते सुवर्चलाकलत्राय चतुर्भुजधराय च उष्ट्रारूढाय वीराय मङ्गलं श्रीहनुमते दिव्यमङ्गलदेहाय पीताम्बरधराय च तप्तकाञ्जनवर्णाय मङ्गलं श्रीहनुमते भक्तदक्षणशीलाय जानकीशोगहारिने सृष्टिकारणभूताय मङ्गलं श्रीहनुमते रम्भावनविहाराय गन्धमादनवासिने सर्वलोकैगनाथाय मङ्गलं श्रीहनुमते पञ्जाननाय भीमाय कालनेमिहरायजा कौण्ठिन्यगोत्रजादाय मङ्गलं श्रीहनुमते केसरीपुत्र दिव्याय सीतान्वेषपरायजा वानराणां परिष्ठाय मङ्गलं श्रीहनुमते